फलमीप्सितं शत्रुप्रशमनं पुण्यः समीप्सितफलप्रदः आयुरारोग्यपूर्तं पुण्यसाधनं हृदय दिशन्ध्यावर्त महादेव पार्वसंवातुलकुम स्तोत्र संपूर्ण धाष्टुशतनामधि उवाच नाम्नां सहस्रं परमं छिन्नमस्तः प्रियं शुभं कथितं भवता शम्भो सद्यशत्रुः निकुन्दनं पुनः पृच्छम्यहं देवं कृपा कुरु ममोपरि सहस्रनाम पाठे च अशुक्तयवमान भवेत् तेन किं पठेत् नाथ तन्मे ब्रूहि कृपामय। श्री सदाशिववाच अष्टोत्तरशतं नाम्नां पठेत् तेन सर्वदा सहस्रनाम पाठस्य फलं प्राप्नोति निश्चितम्। ओमस्य श्री छिन्नमस्ताष्टोत्तरशतनाम स्तोत्र मन्त्रस्य सदाशिव ऋषि अनुष्टुप् छन्द श्री छिन्नमस्ता देवता मम सकल सिद्धि प्राप्ते जपे।